श्री गुरुभ्यो नमः। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। योगसूत्राणाम् उपरि राधामाधव आदर्श संस्कृत महाविद्यालये व्याख्यानमाला चलति। तत्र वयं योगसूत्राणां समाधिपादे वयं स्मः। तत्रापि अन्तिमघट्टे वयं स्मः। तत्र अहं क्षीणवृत्तेः अभिजातस्येव मणेर्गृहीतृग्रहणग्राह्येषु तत्स्थतदञ्जनता समापत्तिः इति सूत्रात् आरभ्य अद्य व्याख्यानं कर्तुं चिकीर्षुः अस्मि। एतावत्पर्यन्तं किं सम्पन्नम् इत्येतत् एकदा कथयित्वा अग्रिमं भागम् अहं कथयितुं चिकीर्षुः। एतावत्पर्यन्तं योगस्य लक्षणं कथितं चित्तवृत्तिनिरोधः इति। तदनन्तरं समाधिं प्रति अङ्गानि कथितानि, अभ्यासवैराग्याभ्यां तन्निरोधः इत्यादि। ततः चित्तस्थितेः उपायाः उक्ताः, अभिमतध्यानाद्वा वीतरागविषयं वा चित्तम् इत्यादिभ्यः। तदनन्तरं ज्ञापकश्च वशीकारः उक्तः, परमाणु परममहत्वान्तोस्य वशीकारः इति सूत्रेण। एवं उक्त्वा सम्प्रति लब्धस्थितिकस्य चित्तस्य यः तावत् चित्तस्थितिं प्राप्तवान् अस्ति तस्य चित्तस्य अथवा तस्य पुरुषस्य किं वा विषयः भवति, किं वा रूपः भवति, सः च संप्रज्ञातयोगः भवति इति इतः परम् उत्तरं पठ्यते। तर्हि कः सः संप्रज्ञातः योगः इत्येतद् वक्तुमेव अधुना सूत्रं प्रवर्तते। क्षीणवृत्तेरभिजातस्येव मणेर्गृहीतृग्रहणग्राह्येषु तत्स्थतदञ्जनता समापत्तिः इति। तत्र अभिजातस्य इत्यस्य अतिस्वच्छस्य इत्यर्थः। अभिजातस्य इत्युक्ते अतिस्वच्छस्य इत्यर्थः। प्रकृते एकेन दृष्टान्तेन सूत्रसमन्वयः भवति। स्फटिकः वर्तते, स्फटिकः स च स्फटिकः अत्यन्तं शुद्धः शुक्लः वर्तते। तस्य पार्श्वे यदा वयं जपाकुसुमं संस्थापयामः तदानीं जपाकुसुमेन सह अयं स्फटिकः अपि रक्तः दृश्यते। तर्हि जपाकुसुमे विद्यमानः यः रक्तरूपः रक्तवर्णः, सः रक्तवर्णः कुत्र आगतः इत्युक्ते स्फटिकेऽपि आगतः। तर्हि स्फटिके विद्यमानः यः शुद्धः शुक्लः रूपः तं वयं त्यजामः, रक्तस्फटिकः इति व्यवहारं कुर्मः। एवमेव प्रकृते अपि अभ्यासवैराग्याभ्यां क्षीणरजस्तमोवृत्तिकस्य चित्तस्य इति समन्वयः। क्षीणवृत्तेः अभिजातस्य इव मणेः इत्यस्य इति एतावत् सूत्रभागस्य। तत्र यथा जपाकुसुमस्थ रक्तवर्णः आसीत् तद्वदत्र क्षीणवृत्तेः चित्तस्य अर्थात् क्षीणरजस्तमोवृत्तिकस्य चित्तस्य किं वर्तते इति पृष्टे स्थूलसूक्ष्मभूतात्मक ग्राह्यग्रहणैक इन्द्रियैः गृहीत्रा पूर्वोक्त अस्मिताख्य पुरुषेण च उपरक्तस्य स्वरूपाभिभवेन या ग्राह्याकारतापत्तिः सह संप्रज्ञातः इति अत्र लिखितम्। तस्य च अयमर्थः स्थूल सूक्ष्म भूतात्मक ग्रहेण यः स्वरूपाभिभवः, तत्रापि स्फटिकस्य स्वरूपस्य अभिभवः जातः। केन अभिभवः जातः? जपाकुसुमस्थ रक्तवर्णेन अभिभवः जातः। अत्रापि स्थूल सूक्ष्म भूतात्मक ग्राह्यग्रहणेन
अत्र पुरुषस्य अभिभवो जायते, स्वरूपस्य अभिभवो जायते। एवं अभिभवेन या ग्राह्याकारता आपत्तिः सा एव संप्रज्ञातः समाधिः इति कथ्यते इति अस्य सूत्रस्य अर्थः। इतोप्येकदा सूत्रं पठित्वा अग्रिमं कथयामि। क्षीणवृत्तेः अभिजातस्येव मणेः ग्रहीतृग्रहणग्राह्येषु तत्स्थ तदञ्जनता समापत्तिः इति। ततः अनन्तरं सा इयं संप्रज्ञाताख्या समापत्तिः अथवा समाधिः अथवा योगः यः वर्तते सः पुनः अवान्तरभेदात् चतुर्धा भवति। चतुर्धा कथं भवति इति चेत् सवितर्का समापत्तिः, निर्वितर्का समापत्तिः, सविचारा समापत्तिः, निर्विचारा समापत्तिः इत्येवं रूपेण चतुर्धा भवति। संप्रज्ञाताख्या समापत्तिः चतुर्धा भवति। तत्र आदिमा समापत्तिः अस्ति सवितर्का समापत्तिः इति। तां समापत्तिं वक्तुम् अग्रिमं सूत्रम् आरभ्यते। तत्र शब्दार्थ ज्ञान विकल्पैः संकीर्णा सवितर्का चतुर्षु समापत्तिषु इत्यर्थः। तत्र इत्यस्य तत्र चतुर्षु समापत्तिषु सवितर्का समापत्तिः नाम एषा का शब्दार्थ ज्ञान विकल्पैः संकीर्णा एव सवितर्का इति। अत्रापि एकेन दृष्टान्तेन वयम् अवगच्छामः। यदा लोके गौः इति प्रयोगः क्रियते तदानीं शब्दार्थज्ञानानि त्रीणि अपि अभिन्नानि एव भासन्ते। गौः इत्युक्ते शब्देन अर्थः, अर्थस्य च ज्ञानं त्रयमपि सकृत् जायते इति हेतोः अत्र किं जातं, गौः इति शब्देन शब्दार्थज्ञानानि त्रीणि यानि वर्तन्ते तानि अभिन्नानि एव भासन्ते। परन्तु तत्र वास्तविक रूपेण भेदस्तु वर्तते। शब्दः भिन्नः, अर्थः भिन्नः, ज्ञानं च भिन्नम्। अतः प्रत्येकः अपि विकल्पः एव। शब्दः इति एकः विकल्पः, अर्थः इति अपरः विकल्पः, ज्ञानम् इति अपरः विकल्पः। तर्हि शब्दार्थ ज्ञान विकल्पैः संकीर्णा सवितर्का। संकीर्णा नाम युक्तम् इत्यर्थः। तर्हि शब्दार्थ ज्ञान विकल्पैः युक्ता समापत्तिः या वर्तते सा समापत्तिः एव सवितर्का समापत्तिः इति सामान्यतः सूत्रस्य अर्थः अस्ति। तर्हि अत्र विशेषेण वयं सवितर्कां समापत्तिम् अवगच्छामः। यदा गौः इति शब्दः श्रूयते तदानीम् अर्थस्य ज्ञानस्य च तर्हि अर्थात् शब्दार्थ ज्ञानानां त्रयाणामपि प्रतीतिः जायते। ततः अनन्तरम् एकः अवास्तविकः अभेदः त्रयाणामपि भवति, तस्य च बोधोऽपि जायते। अवास्तविकस्य अभेदस्य च बोधोऽपि जायते। एवमेव इहापि स्थूलग्राह्य विषयकः यः वितर्कानुगतः योगः अस्ति तस्य अथवा साधकस्य स्थूलग्राह्य विषयकः साक्षात्कारः यदा शब्दार्थ ज्ञानेन अवास्तविक अभेदेन सह मिश्रितः भवति तदानीं सा समापत्तिः एव सवितर्का समापत्तिः इति उच्यते। इति एवं रूपेण सूत्रस्य विशेषेण ग्रहः कर्तुं शक्यते। एवं सवितर्कां समापत्तिम् उक्त्वा द्वितीयां समापत्तिं वक्तुम् आरभते सूत्रकारः। द्वितीया समापत्तिः अस्ति निर्वितर्क समापत्तिः। निर्वितर्क समापत्तिर्नाम स्मृति परिशुद्धौ स्वरूपशून्येवार्थमात्र निर्भासा निर्वितर्का इति। सवितर्कायां समापत्तौ शब्दार्थ ज्ञानैः विकल्पैः युक्तम् अथवा युक्ता समापत्तिः सा भवति सवितर्का समापत्तिः। निर्वितर्कायां समापत्तौ शब्दार्थयोः त्यक्त्वा
केवलम अर्थमात्र निर्भासा केवलेन अर्थेन सह युक्ता समापत्तिः एषा भवति निर्वितर्का समापत्तिः इति। तर्हि स्मृति परिशुद्धो स्वरूपशून्ये स्वरूपशून्ये एव अर्थमात्र निर्भासा निर्वितर्का इति। स्मृति परिशुद्धौ सत्याम् इत्यर्थः। स्मृतेः परिशुद्धिः यदा भवति तदा इत्यर्थः। अर्थमात्र तात्पर्यवता चित्तेन अर्थमात्राभ्यासात् अर्थस्य केवलस्य अभ्यासात् संकेत स्मृतस्य च त्यागे संकेतः शक्तिरूपः संकेतः भवति। गवादि शब्दानाम् अस्मिन्नर्थे एव शक्तिः अस्ति इत्याकारकः यः पदार्थः स एव संकेतः इति पदेन कथ्यते। एवं संकेतः एव स्मृतिः। अत्र संकेतः यः वर्तते सः एव स्मृत्या अस्माकं संस्कारे अवतिष्ठते। तादृश स्मृतेः अपि त्यागे सति तत्कार्यस्य विकल्पस्य अर्थात अर्थस्य विकल्पस्य त्यागात् समाधि प्रज्ञा स्वीयं ग्राहकत्वं प्रज्ञारूपं यत् तेन शून्येन भूत्वा अर्थमात्र निर्भासात् अविकल्पितार्थरूपेण स्वरूपेण एव निर्भर्त्यमाना या समापत्तिः सा समापत्तिः एव निर्वितर्का समापत्तिः इति उच्यते। अर्थात शब्दस्य अर्थस्य च त्यागपूर्वकं केवलम अर्थमात्र निर्भासात् अविकल्पितार्थात् केवलम या ग्राह्यमाना समापत्तिः निर्भर्त्यमाना समापत्तिः सा एव समापत्तिः निर्वितर्का समापत्तिः इति उच्यते। एवं चतुर्षु समापत्तिषु सवितर्का समापत्तिः नामका निर्वितर्का समापत्तिः नामका इत्येवं अस्माभिः ज्ञातम्। इतः परम् एतयैव सविचारा निर्विचारा च सूक्ष्म विषया व्याख्याता इति सूत्रेण अस्माभिः निर्विचारा समापत्तिः कथं भवति इति इतोपि स्पष्टं वक्तुम् एतत् सूत्रम् आगतमस्ति। तस्य सूत्रस्य विषये वयम् अग्रिम व्याख्याने वयं बोद्धुं शक्नुमः इति। एतावत्पर्यन्तम् अद्यतन व्याख्याने भवतु इति चिन्तयित्वा अहमद्य विरमामि। धन्यवादाः।